अथ अष्टादशोऽध्यायः भगवतांशुः कथं प्रणयभावेन भावातीतं हरिं परं वशीकुर्वन्ति वल्लव्यो वद सद्गुरु पुङ्गवा श्रीसद्गुरुरुवाच परमात्मनि गोविन्दे यदा लीनं मनो भवेद् तदैव लभ्यते सोऽपि भावातीतेन चेतसा यथा प्रणयभावेन तस्मिंश्चित्तं विलीयते तथा योगेन साङ्ख्येन तपसापि न लीयते शृङ्गारभावैर्विविधैः गोविन्देन वशीकृताः तमेव आश्रित्य तिष्ठन्ति गोपिका स्त्री स्वभावतः येन केन प्रकारेण श्रीकृष्णस्मरणं भवेत् धर्माधर्म विचारस्तु तदीयानां वृथा वृथा न प्राप्नुवन्ति यं देवं यतयश्चापि योगिनः स एव गोपनारीभिः प्रणयेन वशीकृतः आभीरकन्यका सर्वा नन्दगोपसुतं पतिं लब्धुकामा व्रतं चक्रुः पवित्रे यमुनातटे प्रातरुत्थाय सप्रेम समाहूय परस्परं यमुनातीरम् आजग्मुः सरोरुह सुगन्धितं तीरे निधाय वस्त्राणि कन्यकाः प्रेमपूर्वकम् अन्योन्यम् अभिषिञ्चन्त्यः स्नानं चक्रुः सकौतुकम् परिहासयुतेनापि प्रेमसम्भाषणेन च कङ्कणानां च शब्देन सङ्कीर्णं यमुनावनं जलक्रीडा समासत मानसा गोपकन्यकाः कात्यायनी व्रतं चापि कर्तव्यं नैव सस्मरुः तदा तत्रागतः कृष्णोः गोपबालैः समन्वितः तासां वस्त्राण्युपादाय चारुरोह कदम्बकं तत्र वासांस पश्यन्त्यः स्नानं कृत्वा कुमारिकाः इतस्ततो विचिन्वन्ति यमुना सलिले शुभे उच्चैर्जहास गोविन्दः कदम्बतरम् आश्रितः व्रीडया अवनतास्तस्तुः तं दृष्ट्वा श्यामसुन्दरम् आकण्ठमग्ना सलिले प्रफुल्लकमलाननाः बद्धाञ्जलिपुटाश्चापि प्रार्थयामाजुरच्युतम् गोप्यंशुः वासांसि देहि गोविन्द परिहासं च मा कुरु कर्तव्यस्य व्रतस्यास्य कालोऽयम् अतिवर्तते श्रीभगवानुवाच किं फलं प्राप्तुमिच्छन्त्यः कुरुथै तद्व्रतं शुभं श्रोतुमिच्छामि तद्व्यक्तं वदत व्रजकन्यकाः गोप्यवंशुः क्षेमाय गोकुलस्यास्य भुवनस्यापि माधव वयं कुर्मो व्रतमिदं गर्गाचार्योपदेशतः श्रीभगवानुवाच व्रतस्य हेतुं जानामि सत्यं वदत कन्यकाः युष्माकमेव हृदये वसामि यदहं प्रभुः गोप्यवंशुः यदि त्वं हृदयेशोऽसि श्यामसुन्दरा केशव जानासि भावम् अस्माकम् विज्ञापनम् इदं वृथा श्रीभगवानुवाच फलं प्रदातु कामोऽहं यूयं तु व्रतकर्षिताः तस्मात् तीरम् उपागत्य वासां स्यादाय गच्छत गोप्यवंशुः तिलमात्रपि लज्जाते नैव नैव हि
द्रष्टुमिच्छसि अन्नस्त्वं विवस्त्रा गोपकन्यकाः श्री भगवानुवाच यदि मां लोकभर्तारं भर्तारं प्राप्तुमिच्छत यूयं नागत्य मां शीघ्रं वस्त्राणि प्राप्तुमर्हत गोप्यवंशुः श्याम सुन्दरा गोविन्दा न कुर्याम वयं तथा न ददासि यदि त्वं च नन्दं गत्वा वदेमहि श्री भगवानुवाच एवमस्तु न दास्यामि गृहं गच्छत साम्प्रतं पिता प्रणय संयुक्तो वृद्ध किं मां करिष्यति गोप्यवंशुः गृहं शीघ्रं गमिष्यामो देहि वस्त्राणि माधव कर्तव्यं गृहकर्मास्ति कालोऽयम् अतिवर्तते श्रीभगवानुवाच मयापि श्रीवनं शीघ्रं गन्तव्यं धेनुभिः सह तस्मात् समीपमागत्य वन्दनं कुरुत प्रियाः गोप्यवंशुः अधर्मोऽयं न जानासि लोकनिन्दं च माधव अस्माकं बान्धवानूनं त्वां निन्देयुरितः परं श्रीभगवानुवाच विवस्त्राप्लवनं हेतते पवित्रे यमुनाजले अशास्त्रीयमिति स्मृत्वा प्रायश्चित्तं वदाम्यहं प्रायश्चित्तं हि सर्वेषां पापानां मम वन्दनं ततो मे सन्निधिं प्राप्य नमत प्रेमपूर्वकम् श्री सद्गुरुर्वाच इत्युक्ता गोपिका सर्वा लज्जयावनतास्तदा नेमुस्समीपमागत्य नन्दसूनोर्महात्मनः भगवानपि ता सर्वाः कृपया वीक्ष केशवः स्कन्धे निधाय वासांसि प्रददौ प्रेमपूर्वकं परिधाय स्ववासांसि प्रेमकोपेन संयुताः कटाक्षेनैव ता सर्वा जघ्नुर्गोपालबालकं विचित्राभिः केलिकाभिः एवमेव दिने दिने आह्लादयन् गोपकन्याः चिक्रीडयमुनावने एवं प्रणयभावेन वशीकृत्य जनार्दनं तमेव सस्मरुर्गोप्यो जाग्रत्स्वप्न सुषुप्तिषु श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा इति श्री श्रीकृष्णप्रेमि महाप्रभु विरचिते श्रीवृन्दावनमाहात्म्ये गोविन्दकाण्डे गोपीवस्त्रापहरणं नाम अष्टादशोऽध्यायः जय बोलो श्री प्रेमिकेन्द्र सद्गुरु महाराज की जय।